अथ द्विषष्टितमः सर्गः। स तु राक्षसशार्दूलो निद्रामदसमाकुलः राजमार्गम् श्रियाजुष्टम् ययौ विपुलविक्रमः। राक्षसानाम् सहस्रैश्च वृतः परमदुर्जयः गृहेभ्यः पुष्पवर्षेण कीर्यमाणस्तदा ययौ। स हेमजालविततम् भानुभास्वरदर्शनम् ददर्श विपुलम् रम्यम् राक्षसेन्द्रनिवेशनम्। स तत्तदा सूर्य इवाभ्रजालम् प्रविश्य रक्षोऽधिपतेर्निवेशनम् ददर्श दूरे ग्रजमासनस्थम् स्वयम्भुवम् शक्र इवासनस्थम्। भ्रातुः स भवनम् गच्छन् रक्षो गणसमन्वितः कुम्भकर्णः पदन्यासैरकम्पयत मेदिनीम्। सोऽभिगम्य गृहम् भ्रातुः कक्ष्यामभिविगाह्य च ददर्शोद्विग्नमासीनम् विमाने पुष्पके गुरुम्। अथ दृष्ट्वा दशग्रीवः कुम्भकर्णमुपस्थितम् तूर्णमुत्थाय सम्भ्रष्टः सन्निकर्षमुपानयत्। अथासीनस्य पर्यङ्के कुम्भकर्णो महाबलः भ्रातुर्ववन्दे चरणौ किम् कृत्यमिति चाब्रवीत्। उत्पत्य चैनम् मुदितो रावणः परिषस्वजे सभ्रात्रा सम्परिष्वक्तो यथावच्चाभिनन्दितः। कुम्भकर्णः शुभम् दिव्यम् प्रतिपेदेवरासनम् स तदासनमाश्रित्य कुम्भकर्णो महाबलः संरक्तनयनः क्रोधाद् रावणम् वाक्यमब्रवीत्। किमर्थमहमादृत्य त्वया राजन् प्रबोधितः शंस कस्माद्भयम् तेऽत्र को वा प्रेतो भविष्यति। भ्रातरम् रावणः क्रुद्धम् कुम्भकर्णमवस्थितम् रोषेण परिवृत्ताभ्याम् नेत्राभ्याम् वाक्यमब्रवीत्। अद्य ते सुमहान् कालः शयानस्य महाबला सुषुप्तस्त्वम् न जानीषे मम रामकृतम् भयम्। एष दाशरथिः श्रीमान् सुग्रीवसहितो बली समुद्रम् लङ्घयित्वा तु मूलम् नः परिकृन्तति। हन्त पश्यस्व लङ्कायाम् वनान्युपवनानि च सेतुना सुखमागत्य वानरैकार्णवम् कृतम्। ये राक्षसा मुख्यतमा हतास्ते वानरैर्युधि वानराणाम् क्षयम् युद्धे न पश्यामि कथञ्चन। न चापि वानरा युद्धे जितपूर्वाः कदाचन तदेतद्भयमुत्पन्नम् त्रायस्वेह महाबला। नाशयत्वमिमानद्य तदर्थम् बोधितो भवान् सर्वक्षपितकोशम् च सत्त्वमभ्युपपद्य माम्। त्रायस्वे माम् पुरीम् लङ्काम् बालवृद्धावशेषिताम्। भ्रातुरर्थे महाबाहो कुरु कर्म सुदुष्करम् मयैवम् नोक्तपूर्वो हि भ्राता कश्चित् परन्तप। त्वय्यस्ति मम च स्नेहः परा सम्भावना च मे देवासुरेषु युद्धेषु बहुशो राक्षसर्षभा। त्वया देवाः प्रतिव्यूह्य निर्जिताश्चासुरायुधि तदेतत्सर्वमातिष्ठ वीर्यम् भीमपराक्रम। न हि ते सर्वभूतेषु दृश्यते सदृशो बली। कुरुष्व मे प्रियहितमेतदुत्तमम् यथा प्रियम् प्रियरणबान्धव प्रिया। स्वतेजसा व्यथय सपत्नवाहिनीम् शरद्घणम् पवन इवोद्यतो महान्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 62तमः सर्गः।